श्रीमद् वाल्मीकि रामायणं किष्किंधा कांडं षोडशः सर्गः तारां निर्भत्स्य वालिनो युद्धार्थं निर्गमनं ततः सुग्रीवेन सह घोरः संग्रामः तत्र च सुग्रीवमार्तं पश्यता रामेण वाली शरेणोरसि ताडितः क्षितौ पपात तामेवं ब्रुवतीं तारां ताराधिपनिबाननां वाली निर्भत्सयामास वचनं वे ये चेतमब्रवीत् गर्जतोऽस्य सुसंरन्धं भ्रातुशत्रोर्विशेषतः मर्शयिष्यामि केनापि कारणेन वरानने अदर्शितानां शूराणां समरेष्वनिवर्तिनां धर्षणामर्षणं भीरु मरुणादधि ऋच्यते सोढुं न च समर्थोऽहं युद्धकामस्य संयुगे सुग्रीवस्य च संरम्भं हीनग्रीवस्य गर्जितं न च कार्यो विषादस्ते राघवं प्रति मत्कृते धर्मज्ञस्य कृतज्ञस्य कथं पापं करिष्यति निवर्तस्य सहस्रीभिः कथं भूयोऽनुगच्छसि सौहृतं दर्शितं तावन्मयि भक्तिस्त्वया कृता प्रतियोत्स्याम्यहं गत्वा सुग्रीवं जहि संभ्रमं दर्पं चास्य विनेष्यामि न च प्राणैर्वियोक्ष्यते अहं ह्याजिस्थितस्य करिष्यामि यदीप्सितम् वृक्षैर्मुष्टिप्रहारैश्च पीडितः प्रतियास्यति न मे गर्वितमायस्तं सहिष्यति दुरात्मवान् कृतं तारे महासहायत्वं दर्शितं सौहृदं मयि शापितासि मम प्राणैर्निवर्तस्वजनेन च अलं जित्वा निवर्तिष्ये तमहं भ्रातरं रणे तं तु तारा परिष्वज्य वालिनं प्रियवादिनी चकार रुदति मन्दं दक्षिणा सा प्रदक्षिणं ततः स्वस्त्ययनं कृत्वा मन्त्रविद्विजये विजयैषिणी अन्तःपुरं सह स्त्रीभिः प्रविष्टा शोकमोहिता प्रविष्टायां तु तारायां सह स्त्रीभिः स्वमालयम् नगर्या निर्ययौ क्रुद्धो महासर्पैव श्वसन् स निःश्वस्य महारोषो वाली परमवेगवान् सर्वतश्चारयन् दृष्टिं शत्रुदर्शनकाङ्क्षया सददर्श ततः श्रीमान् सुग्रीवं हेमपिङ्गलं सुसंवीतम् अवष्टब्दम् दीप्यमानमिवानलं तं स दृष्ट्वा महाबाहुः सुग्रीवं पर्यवस्थितं गाढं परिदधे वासो वाली परमकोपनः स वाली गाढसंवीतो मुष्टिमुद्यम्य वीर्यवान् सुग्रीवमेवाभिमुखो ययौ योद्धुं कृतक्षणः श्लिष्टं मुष्टिं समुद्यम्य संरब्धतरमागतः सुग्रीवोऽपि समुद्दिश्य वालिनं हेममालिनं तं वाली क्रोधतां राक्षं सुग्रीवं रणकोविदम् आपतन्तं महावेगम् इदं वचनमब्रवीत् एष मुष्टिर्महान् बद्धो गाढसुनि सुनियताङ्गुलिः मया वेगं मुत्कस्ते प्राणानादाय यास्यति एवमुक्तस्तु सुग्रीवः क्रुद्धो वालिनमब्रवीत् तव चैष हरन् प्राणान् मुष्टिः पततु मूर्धनि ताडितस्तेन तं क्रुद्धः समभिक्रम्य वेगतः अभवच्छोणिता छोणितो द्वारी सा पीड इव पर्वतः सुग्रीवेण तु निःशङ्कं सालमुत्पाट्य तेजसा गात्रेष्वभिहितो वाली वज्रेणेव महागिरिः स तु वृक्षेण निर्भग्नः सालताडन विह्वलः गुरुभारभराक्रान्ता नौ हि समार्थेव सागरे तौ भीमबलविक्रान्तौ सुपर्णसमवेगितौ
प्रयुद्धौ गौरवपुषौ चन्द्रसूर्याविवाम्बरे परस्परमिघ्नमित्रघ्नौ चित्रान्वेषण तत्परौ ततो वर्धतवाली तु बलवीर्य समन्वितः सूर्यपुत्रो महावीर्यः सुग्रीव परिहीयत वालिना भग्नदर्पस्तु सुग्रीवो मन्दविक्रमः वालिनं प्रति सामर्शो दर्शयामास राघवं वृक्षैः सशाकैः शिखरैः वज्रकोटि निबैर्नखैः मिष्टिभिर्जानुभिर्बाहुभिश्च पुनः पुनः तयोर्युद्धम् अभूत् घोरम् वृत्रवासवयोरिव तौ शोणिताक्तौ युध्येतां वानरौ वनचारिणौ मेघाविव महाशब्दैः तर्जमानौ परस्परं हीयमानम् अताम् पश्यत् सुग्रीवं वानरेश्वरं प्रेक्षमानं दिशश्चैव राघवस्तु मुहुः ततो रामो महातेज आर्तं दृष्ट्वा हरीश्वरं सशरं वीक्षते वीरो वालिनो वदकाङ्क्षया ततो धनुषि सन्धाय शरमाशी विशोपमं पूरयामास तच्छापं कालचक्रमिवान्तकः तस्य ज्यातलघोषेण त्रस्ताः पत्ररथेश्वराः प्रदुद्रुवुर्मृगाश्चैव युगान्तैव मोहिताः मुक्तस्तु वज्रनिर्घोषः प्रदीप्ता शनिसन्निभः राघवेण महाबानो वालिवक्षसि पातितः ततस्तेन महातेज वीर्ययुक्तः कपीश्वरः वेगेनाभिहतो वाली निपपातमहीतले इन्द्रध्वज इवो दूतः पौर्णमास्यां महीतले आश्वयुक्त समये मासे मासी गतसत्त्वो विचेतमः विचेतनः बाष्पसंरुद्धकण्ठस्तु वाली चातस्वरश्रनैः नरोत्तमः काल इवान्तकोपमं शरोत्तमं काञ्चनरूपभासितं ससज्जदीप्तं तममित्रमर्दनं मधूममग्निं मुखतो यथा हरः सधूममग्निं मुखतो यथा हरः अतोक्षितक्षोणिततोयविस्रवैः प्रपुष्पिताशोक इवाचलोद्र लोद्गतः विचेतनो वासवसूनुराहवे प्रभंशितेन्द्रध्वज वक्षितिं गतः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे षोडशः सर्गः।